चन्द्रानिर्मयी लक्ष्मी जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनि तस्याहिरण्यबिन्देयं कामस्वपुरुषानहम् अस्मपुरमारथमभ्याहकिनादा प्रबोधिनि श्रियं देवीमपाहि श्रीमां देवी दर्शनाम् कंसोऽस्मिना हिरण्यप्राकार मद्राज्वलन्ति तत्ता तर्पयन्ति पद्मेस्थिता पद्मवर्णा चन्द्राप्रभा यशसा ज्वलन्ति श्रियमलोके देवदुष्टा पुराणा तां पद्मदेवी सममर्हं लक्ष्मीर्नयनसदा आदित्यवदनो तपसोदिदातो वनस्पति तमवृक्षोपविल्यः तस्य फलानि तपसानुदन्तु मायान्तराया सराया अलक्ष्मी उपेतु मां देवसखः कृतिश्चामनिरासः प्रादुर्भूतोऽसि मे चिद्दिवासमलां निष्ठामलक्ष्मीनाशयाम्यहम् आभूतेव समूर्धिं सर्वदा मे गृहा गन्धद्वारान्तराभस्सामित्यपृष्ठां गणेशनि ईश्वरी सर्वभूतानां तामि होमुहीन्द्रियं मनसः काममागुर्वीवाससत्यमसेवहि पशुनारुपमन्नस्यामयि श्रीशयनाभ्रसः शतमेनापजभन्तामयि सद्भवकर्तमम् श्रियं माश्रयमे कुले मातरं पद्ममालिनीम् आपसु चन्दोषिधाने चिकितावसमे गृहे नीकदेवि मातरं श्रियमाश्रय मे कुले अभ्रापुष्करिणी पुष्ठे किङ्करारत्नमालिनी चन्द्राभिरण्मयी लक्ष्मी जातवेदममावह अभ्राजाकरिणी यष्ठी शुभतां देवमालिनीम् सूर्याभिरण्मयी लक्ष्मी जातवेदममावह तामामह जातवेदो लक्ष्मीमनपगामिनी दशाभिरण्यप्रभुदेवामुपासस्वनविद्येयं पुरुषानहम् अत्राजामहोत्राः देवी न विद्महे विष्णुपत्नीय धीमहि तन्नो लक्ष्मी प्रचोदयात् यः सुजे प्रयतो भूतानुहुयादजमन्यः शुक्लं पञ्चदशा सन्दासिकामः सततं रवित् ॐ पतमालिनी पद्म उरु पद्माक्षी पद्मसम्भवि चन्द्रभजस्व पद्माक्षी जितसौख्यालभाव्यः अश्वदाये सगुणाये धनदाये महाधनम् धनमेतु सदा देवी सर्वकामाश्च देहि मे पुत्रं पौत्रं धनं धानं भक्तस्वागतवीरणं प्रजालं भजसे माता आयुषं करोतु मां चन्द्राभां लक्ष्मीविशालां सूर्याभां प्रियमीश्वरि चन्द्रासुजां निवर्णाभां प्रियलक्ष्मीममाहुयि धनं लक्ष्मी धनं चन्द्रो धनं सूर्यधनं पशु धनमित्र बृहस्पति तरुणो धनमस्नुते वैनतेया सोमं पिबः सोमं पिबतु पुत्रः सोमं धनस्य सोमिनः मह्यं ददातु सोमिनः न क्रोधा न समासज्जं न लोभना सुधापति भवन्ते कुतपुण्यालाः जपतां सदा आनन्दकर्तमश्चैवाचिक्लेत इति विस्मृतः ऋषयश्च श्रियपुत्राश्च स्वयं श्री एव देवता या लक्ष्मी सिद्धु सत्तोता पूषधेन पुनर्वसु पद्मा विश्वावसु देवी। दर्शनानादुषिता गृहं यः सुदीपयतो भूत्वा जुहुयात् सहसे जयश्री सुधीरमे नित्यौ सति सत्तापरायणः सागित्यजाति पद्माखे सदा विष्णु इमं प्रभौ वसन्तु देवि भावरे दिवो अभ्रस्य विद्युता रोहन्तु सर्वबीजानि अपब्रह्मदिसूदहि। ॐ सहस्रशिरिषा पुरुषाः सहस्राक्षो सहस्रवान् सबोधिको सर्वतः सुताकनिष्ठो जसागुणौ पुरुखण्डेनं सर्वं जगभूतं सभार्यं उतामृतदशेषालोचनन्नेनातिरोहमि एतावानस्य महिमादायागुस्य पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामुदं दिवि त्रिपादुत उदिपुरुषः पादोदया भवत्पुनः ततो विश्वं चक्रं वशनाय अभि ततो वीरानजायत विराजो अधिपुरुषः सदा गोत्परिजुतापचातुमे मधुगुरः तस्मादज्ञासर्वभूतः संस्कृतं कुशलार्यम् तसो गोतायुजग्रेमयज्ञानारण्यागम्यास्वदि तस्मादज्ञासर्वभूतः रूपधामानि जग्गिरे सन्दागुसि जग्गिरे तस्मादजो तस्मादजायत तस्माद् अजायन्त देके जायतः कामोह जग्गिरे तस्माजाता अजावयः गन्धज्ञाते प्रोक्षन्मुरुखं दानमग्नम् तेन देवा अयजन्त सध्यार्षयश्चले गन्धज्ञं महसि प्रोक्षन्मुरुखं दानमग्नम् तेन देवा अयजन्त सत्यार्षयश्चले सत्पुरुषङ्करधूपनिधानगणपयन्न मुखं किमशादे किं बाहु किमरूपाण उच्यते रावणस्य मुखमासीत् बाहुरः जन्मकृतः गुरुतरस्य तदवस्यामन्यासुरो अजायतः चन्द्रमा मनसो जातो चक्रसोजो अजायत सतार्वायुस्य प्राणश्च मुखदग्निरजायत काव्या आसीदन्तरिक्षकोशिरातौः समवर्तत पद्याभमे विशसोत्रा तथा लोका अकल्पयन् तत्पुरुषेण हविषादेवाजन्मदन्मदम् वसन्त अचारिराजं विषयेन्मं शरद्भवे सत्यः शासन् परिधयते सत्ता समिधा सुधा देवाजजगं तनमान अवगं पुरुषं वसु उन्दकीरजगं मयजन्त देवास्थानि धर्माणि प्रथमान्यासन्नं देहनागमहिमाल सदन्त प्रकृति साध्या सत्यदेवः विश्वकर्मणः समवर्तमाग्रे पश्य पुष्टानि तद्रूपमेते तन्मतस्य देवत्वमाजानमपि वेदाहमेतं पुरुषं महत्तमादित्यवरतं तमसा पुरताम् तमेव विद्वा अयमर्तमेधीनन्दमन्था विद्यते अयनायः प्रजापतिशरते गणभेत्तरजायमानो बहुधा विजायते तस्य जोनि परिवसन्ति धीरा तस्मिन् तत्पूर्वबलानि विश्वा युगे आनपति भूदेवानां पुरोहितं पूर्वजोनि देवदातो नमोरुदाय ब्रह्मै ऋतं राघं जनयन्त देवा अग्रे तत्कुर्वन्न यस्येव ब्राह्मणो विद्वान् स देवा अधन्महे ॐ शिशतेरपिशवन्या अहोरात्रे पार्श्वेन गणानि स्वपमस्ति नो व्यातत्मा इष्टविशालमपरिशालमपि।